वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतम्। अहं चिरावूरि कृष्णानन्तपद्मनाभः राष्ट्रीयसंस्कृतसंस्थानस्य शृङ्गेरी परिसरस्थस्य राजीव गान्धी परिसरस्य व्याकरणविभागे प्राध्यापकः अस्मि। सम्प्रति वयं परिभाषेन्दुशेखरस्य षड्विंशतितमं पाठं पठामः। तस्मिन् पाठे साम्प्रतिकाभावे भूतपूर्वगतिः, बहुव्रीहौ तद्गुणसंविज्ञानमपि, चानुकृष्टन्नोत्तरत्र इति तिस्रः परिभाषाः वर्तन्ते। ताः परिभाषाः अधिकृत्य अस्मिन् पाठे वयं पठामः। अत्र पाठ्यांशस्य मुख्यांशाः एवं वर्तन्ते। अत्र पाठ्यांशस्य मुख्यांशाः एवं वर्तन्ते। उगिदचामिति सूत्रे अधातुग्रहणस्य वैयर्थ्यशङ्काविचारः। तद्वैयर्थ्यमेव, अधातुग्रहणस्य वैयर्थ्यमेव अत्र साम्प्रतिकाभावे भूतपूर्वगतिः इति परिभाषां ज्ञापयति। एवमेव साम्प्रतिकाभावे भूतपूर्वगतिः इत्यस्य न्यायसिद्धत्वमपि सम्प्रति अस्मिन् पाठे वयं पठामः। ततश्च तस्यां परिभाषायां बहुव्रीहिसमासः उपलब्धः वर्तते अतिङ् इत्यत्र। अतः बहुव्रीहौ तद्गुणसंविज्ञानमपि इति परिभाषा अपि अत्र पठ्यते। तत्र तद्गुणसंविज्ञानबहुव्रीहिः, अतद्गुणसंविज्ञानबहुव्रीहिः इति बहुव्रीहिः द्वेधा वर्तते। एवं तस्य समासस्य अर्थवर्णनमपि वयम् अत्र पाठे पश्यामः। एवमेव चेन अनुवृत्तस्य अन्यत्र अनुवृत्तौ कः दोषः भवति, एवं चानुकृष्टन् नोत्तरत्र इति परिभाषायाः विषयेपि अत्र सम्प्रति वयं पाठं पठामः। एवमेव चानुकृष्टं नोत्तरत्र इति परिभाषायाः ज्ञापकत्वं किं, ज्ञापकत्वप्रदर्शनम् एवम् अनित्यत्वप्रदर्शनं च वयं पठामः। अन्ततः चानुकृष्टन्नोत्तरत्र इति परिभाषा नास्ति इति यथा भाष्यं भाष्यविरुद्धता अत्र उच्यते। पूर्वत्र गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषायाम् उपपदमतिङ् इति सूत्रस्य सञ्चारः कृतः। अतिङ्ग्रहणस्य प्रयोजनमपि तत्र प्रतिपादितम्। एवं व्याघ्री, कच्छपि इत्यादीनि रूपाण्यपि तया परिभाषया सिद्ध्यन्ति इति तत्र साधितम्। तत्र सूत्रे उपपदम् अतिङ् इति सूत्रे अतिङ् इत्यत्र तिङा धातोः उपस्थितिर्वर्तते। अतः अधातुग्रहणवैयर्थ्यमूलिकां साम्प्रतिकाभावे भूतपूर्वगतिः इति परिभाषां वयं पठामः। एवमेव बहुव्रीहौ द्वैविध्यं वर्तते। तद्गुणसंविज्ञानबहुव्रीहिः, अतद्गुणसंविज्ञानबहुव्रीहिः इति तदपि वयं पठामः। चानुकृष्टन्नोत्तरत्र इति परिभाषा वर्तते, या च भाष्य असम्मता, तामपि अत्र पठामः। सम्प्रति साम्प्रतिकाभावे भूतपूर्वगतिः इति परिभाषायाः विचारं कुर्मः। उगिदचां सर्वनामस्थाने धातोः इति सूत्रेण अधातोः उगितः नलोपिनः अञ्चतेश्च नुमागमः स्यात् इति नुमागमः विधीयते। मघवान् इति तस्य उदाहरणं। मघवन् इति प्रातिपदिकात् सुप्रत्यये मघवा बहुलम् इत्यनेन तृ इत्यन्तादेशः भवति। तृ इत्यत्र ऋकारस्य उपदेशे जननासिक इत्यनेन इत्संज्ञायां लोपे तकारमात्रम् अवशिष्यते। स च आदेशः जायमानः नकारस्य स्थाने भवति। तथा च मघवन्त् सु इति जाते
उगिदचां सर्वनामस्थाने धातोः इत्यनेन नुमागमः विधीयते। तथा च मघवन्त सु इति जाते हल्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सुलोपः। संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपे उपधा दीर्घे मघवान् इति रूपम्। अत्र मघवन् सु इत्यवस्थायां मघवा बहुलम् इत्यनेन तकारः अन्तादेशः क्रियते। तथा च मघवत् सु इति जाते नुमागमे कृते मघवन्त सु इति भवति। एवं हल्यादिना लोपः, ततश्च संयोगान्तस्य लोपः इत्यनेन लोपः, एवं नकारस्य उपधास्थाने स्थितिरस्ति इति हेतोः दीर्घे कृते च मघवान् इति रूपं भवति। एवं अत्र अचाम् इति उगिदचाम् इति सूत्रे अधातोः उगितः नलोपिनः अञ्चतेश्च नुमागमः स्यात् इत्युक्तम्। तत्र अचाम् इत्यनेन लुप्तनकारस्य अञ्चतेः अनुकरणं क्रियते। तस्य किमर्थं तथा अचाम् इति अनुकरणम् इति चेत् प्राङ् प्राञ्चौ प्राञ्चः इत्यत्र प्रपूर्वक अञ्चुधातोः क्विन् प्रत्ययः। एवं अत्र क्विन् प्रत्ययं निमित्तीकृत्य अनिदितां हलौपधायाः किङिति इति सूत्रेण नलोपः न भवति। यतः न पूजनात् इत्यनेन समासान्तः निषिद्धः। एवं नाञ्चेः पूजायाम् इत्यनेन पूजार्थक अञ्चुधातोः अनिदितां हलौपधायाः किङिति इति सूत्रेण प्राप्तस्य नकारलोपस्य निषेधः कृतः। एवञ्च उगिदचाम् इति सूत्रे अचाम् इत्यनेन लुप्तनकारकः यः अञ्चधातुः तस्यैव ग्रहणम् इति लब्धम्। तत्र अधातोः उगितः इत्यनेनैव निषेधे सिद्धे प्राङ् प्राञ्चौ प्राञ्चः इत्यत्र नुमागमनिषेधे सिद्धे अचाम् इति व्यर्थम्। यतोहि यदा क्विन् प्रत्ययः क्रियते तदानीं तस्य कृत्वात् धातुत्वाभावात् अधातोः इत्यनेनैव सिद्धे अचाम् इति व्यर्थम्। व्यर्थीभूय धातोश्चेदुगित्कार्यं तर्ह्यञ्चतेरेवेति नियम्यते। धातोश्चेदुगित्कार्यं तर्ह्यञ्चतेरेवेति नियम्यते इत्यनेन स्रंसु ध्वंसु इत्यनयोः धात्वोः क्विप्रत्यये कृते अनिदितां हलौपधायाः किङिति इत्यनेन नकारस्य लोपे स्रस् ध्वस् इति जाते अस्य प्रातिपदिकत्वात् सुप्रत्यये हल्याभ्यो दीर्घात् स्युतिस्य पृक्तं हल् इत्यनेन सुलोपे स्रस् इति जाते वसुस्रंसुध्वंस्वनडुहान्दः इत्यनेन दत्वे स्रद् वावसाने इत्यनेन चर्त्वे स्रत् इति स्रद् इति च रूपे भवतः। इदानीं धातोश्चेद् उगित्कार्यं तर्हि अञ्चतेरेव उगिन्निमित्तकं कार्यं यदि भवति तर्हि लुप्तनकारक अञ्चधातोरेव भवति इति ज्ञापनेन एतदितरत्र उगित्वनिमित्तकं कार्यं न भवति। अतः अधातोः उगितः इत्यनेनैव सिद्धे एतत् अचामिति ग्रहणं धातोश्चेदुगित्कार्यं तर्ह्यञ्चतेरेवेति नियम्यते। स्रत् ध्वत् इति च प्रयोजनं भवति। एवं नियमेन अधातुग्रहणं व्यर्थीभूय साम्प्रतिकाभावे भूतपूर्वगतिः इति परिभाषां ज्ञापयति। यतोहि अधातुग्रहणं व्यर्थं कथं भवति इति चेत् धातोश्चेद् उगित्कार्यं तर्हि अञ्चुधातोरेव भवति। अञ्चुधातु व्यतिरिक्तस्य धातोः उगिन्निमित्तकं कार्यं न भवति। तत्रापि अञ्चधातोः यः लुप्तनकारकः अञ्चधातुः तस्यैव भवति, तदितरस्य न भवति इत्यनेनैव नियमेनैव प्राङ् प्राञ्चौ प्राञ्चः इत्यादौ नुमागमवारणसम्भवे
अधातुग्रहणं व्यर्थीभूय साम्प्रतिकाभावे भूतपूर्वगतिः इति परिभाषां ज्ञापयति। ज्ञापितायां तु सम्प्रति क्विबन्ततां निमित्तीकृत्य अधातुत्वम् अस्ति चेदपि भूतपूर्व धातुत्वमादाय अधातोः इति निषेधे प्राप्ते तत्र अधातुग्रहणं स्वांशे चरितार्थं भवति। धातोश्चेद् उगित्कार्यं तर्हि यञ्चतेरेवेति नियम्यते इति नियमेनैव लुप्तनकार अंचव्यतिरिक्तधातोः उगिन्निमित्तककार्यं न भवति इत्यनेन अधातुग्रहणं व्यर्थीभूय साम्प्रतिकाभावे भूतपूर्वगतिः इति परिभाषां ज्ञापयति। परिभाषायाः स्वरूपं भवति साम्प्रतिकाभावे भूतपूर्वगतिः इति। सम्प्रति भवः साम्प्रतिकः, पूर्वं भूतः भूतपूर्वः, भूतपूर्वे चरट् इति निर्देशेन भूतशब्दस्य पूर्वनिपातः। सम्प्रति भवः साम्प्रतिकः नाम विशेषणतया विद्यमानः धर्मः। विशेषणं हि विद्यमानं सत् इतरव्यावर्तकं भवति। एवञ्च साम्प्रतिकस्य धर्मस्य अभावेपि विशेषणतया विद्यमानस्य धर्मस्य अभावेपि उपलक्षितस्य धर्मस्य ज्ञानम् आश्रयते। गतिः इत्यत्र ज्ञानम् इत्यर्थः विव्रियते। एवञ्च इदानीन्तनस्य धर्मस्य अभावेपि विशेषणतया विद्यमानस्य धर्मस्य अभावेपि उपलक्षितस्य धर्मस्य ज्ञानम् आश्रित्य तन्निबन्धनं कार्यं कर्तुं शक्यते इति परिभाषायाः अर्थः भवति। तथा च सम्प्रति क्विबन्तत्वनिमित्तक प्रातिपदिकत्वसत्त्वेपि भूतपूर्व धातुत्वमादाय अधातोः इति निषेधे प्राप्ते तत्र तस्य निषेधसिद्ध्यर्थम् अधातुग्रहणं चरितार्थं भवति। न्यायसिद्धा अपि इयं परिभाषा वर्तते। यतोहि मन्त्रिदृष्टान्तः वर्तते। अर्थात् कश्चन मन्त्री कस्यचित् कार्यक्रमस्य उद्घाटनार्थम् आहूतश्चेत् यदि अङ्गीकृतवान् सः मन्त्री ततश्च यदि तं कार्यक्रमं प्रति आगन्तुं न शक्नोति तदा भूतपूर्वमन्त्रिणम् आह्वयन्ति लौकिकाः। तेन कार्यं सम्पादयन्ति लौकिकाः। तद्वदेव साम्प्रतिकस्य धर्मस्य अभावेपि भूतपूर्वधर्मम् उपलक्षिततया विद्यमानं धर्मम् आश्रित्य कार्यस्य ज्ञानं सम्पादनीयम् इति। अतएव वृद्धाः ये संगीतज्ञाः पंडिताः तेषां सम्मानने वृद्धदशायां दन्ताभावात् सम्यक् गानं कर्तुं न शक्नुवन्ति चेदपि भूतपूर्वगानवत्वमादाय एव ते सम्मान्यन्ते। अस्याः परिभाषायाः प्रयोजनं भवति गोमत्यतेः क्विप् गोमान् इत्यत्र नुमागमसिद्धिः इति। गावः अस्य सन्ति इत्यस्मिन्नर्थे गोशब्दात् तदस्यास्त्यस्मिन्निति मतुप् इति सूत्रेण मतुप् प्रत्यये गोमत् इति जाते गोमन्तम् आत्मनः इच्छति इत्यस्मिन्नर्थे सुप आत्मनः कियच् इति सूत्रेण कियच् प्रत्यये गोमत्या इति भवति। अयं क्यच् प्रत्ययः सनादिषु अस्ति इति हेतोः सनाद्यन्ता धातवः इति सूत्रेण धातुसंज्ञायां तस्मात् कर्तरि क्विपि गोमत्या क्विप् इति जाते क्विप् सर्वलोपी प्रत्ययः। अतः वकारस्य
वेरपृक्तस्य इत्यनेन लोपे सः सर्वलोपी प्रत्ययः भवति। तं प्रत्ययं निमित्तीकृत्य प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन प्रत्ययलक्षणमाश्रित्य अतो लोपः इत्यनेन अकारस्य लोपे गोमत्य इति जाते यकारस्य लोपे कृते गोमत् इति प्रातिपदिकं भवति। सम्प्रति क्विबन्ताः विजन्ताश्च प्रातिपदिकत्वं न जहति, धातुत्वमपि न मुञ्चति। अत्र गोमन्तम् आत्मनः इच्छति इत्यस्मिन्नर्थे क्यच् प्रत्ययः कृतः। सः इदानीं धातुः सम्पन्नः। अनन्तरं क्विप्रत्यये कृते अयञ्च क्विप्रत्ययः कृत्सु अस्ति इति हेतोः कृत्तद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञा भवति। एवं क्यच् प्रत्यये कृते क्यजन्तस्य सनाद्यन्ताधातवः इति सूत्रेण धातुसंज्ञा अपि वर्तते। तर्हि ते क्विबन्ताः विजन्ताश्च प्रातिपदिकत्वं न परित्यजन्ति, धातुत्वमपि न परित्यजन्ति। अतः उभयविधधर्माः सन्ति इति कस्यापि धर्मस्य त्यागाभावे प्राप्ते अधातुभूतपूर्वत्वमादाय अत्र नुं भवत्येव। यतोहि अधातुभूतपूर्वत्वं नाम क्विप्रत्यये कृते तस्य प्रातिपदिकत्वं वर्तते, न धातुत्वं। किन्तु ततः पूर्वं क्यच् प्रत्यये कृते धातुत्वं वर्तते। ततः पूर्वं गोमान् इति गावः अस्य सन्ति इति अधातुभूतपूर्वत्वं वर्तते। तथा च तद् अधातुभूतपूर्वत्वं गोमत् इत्यत्र विद्यमानं क्यच् क्विपोः पूर्वं विद्यमानं धर्ममादाय तत्र नुमागमः भवत्येव। अतः गोमान् इव आचरति गोमत्यति इत्यत्र तस्मात् क्विप्रत्यये कृते नुमागमसिद्धिः अस्य प्रयोजनं भवति। अस्याः परिभाषायाः स्पष्टता नामी इति सूत्रे, एवं उगिदचां सर्वनामस्थाने धातोः इति सूत्रे, एवं जुसिचा इति सूत्रे च भाष्यकारैः दर्शिता। अर्थात् उगिदचां सर्वनामस्थाने धातोः नामी जुसिचा इति सूत्रेषु इयं परिभाषा स्पष्टा। बहुव्रीहौ तद्गुणसंविज्ञानमपि इति परिभाषां प्रकृते पठामः। पूर्वस्यां परिभाषायाम् उगित् इत्यत्र उक् इत् यस्य सः उगित् इति बहुव्रीहिप्रसङ्गः समागतः। तर्हि बहुव्रीहिप्रसङ्गः समागतश्चेत् तत्र बहुव्रीहौ द्वैविध्यं वर्तते। अनेकमन्यपदार्थे इति सूत्रेण बहुव्रीहिसमासः विधीयते। अयं तद्गुणसंविज्ञानबहुव्रीहिः एवं अतद्गुणसंविज्ञानबहुव्रीहिः इति द्विविधः वर्तते। तद्विषये अनेकमन्यपदार्थे इति सूत्रेण अनेकं प्रथमान्तम् अन्यस्य पदस्य अर्थे विद्यमानं समस्यते, सः बहुव्रीहिः इति तत्र अनेकमन्यपदार्थे इति सूत्रस्य अर्थः। अर्थात् अन्यपदार्थे रूपे अर्थे बहुव्रीहिसमासः विहितः। चित्रगुः सर्वादीनि सर्वनामानि इति उदाहरणानि। चित्राः गावः यस्य सः इत्यस्मिन्नर्थे चित्रा जस् गो जस् इत्यवस्थायाम् अनेकमन्यपदार्थे इति सूत्रेण समासे प्रातिपदिकसंज्ञायां सुब्लुकि पुंवद्भावे गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वे चित्रगु इति रूपम्। अत्र चित्राः गावः यस्य
इति सः अन्यपदार्थः चित्रगोस्वामी वर्तते। यतोहि चित्रगुशब्दस्य न चित्रत्वम् अर्थः अथवा गावः अर्थः। चित्राः गावः यस्य समस्यमान चित्र गोपद व्यतिरिक्तस्य पदस्य अर्थः यः गोस्वामी वर्तते तत्स्वामी सः अर्थः। तस्मिन् अर्थे अयं बहुव्रीहि समासः विहितः। एवञ्च अन्यपदार्थे बहुव्रीहिः विधीयते इति अत्र आगतम्। एवमेव सर्वादीनि सर्वनामानि इत्यत्र सर्वः आदिः येषां तानि सर्वादीनि इति अत्र बहुव्रीहि समासः विहितः। सर्वः आदिः येषाम् इत्यनेन अन्यपदार्थः विश्वादिसमुदायः। एवञ्च उद्भूतावयवभेदसमुदायः। तथा च तस्मिन् अर्थे सर्वादीनि इत्यत्र बहुव्रीहि समासः उक्तः। सर्वशब्दस्य इदानीं तद्गुणसंविज्ञानबहुव्रीहिः इति एतावता नोक्तम् इति हेतोः सर्वनामसंज्ञा न भवेत्। यतोहि अन्यस्य पदस्य अर्थे अत्र बहुव्रीहि समासः विधीयते। सर्वशब्दस्य उदाहरणानि वर्तन्ते सर्वस्मै, सर्वस्मात्, सर्वस्मिन्, सर्वेषाम् इत्यादीनि। सर्वशब्दस्य सर्वनामसंज्ञायाः अभावे सर्वनाम्नस्मै इति, ङसिङ्योः स्मात्स्मिनौ इति, आमिसर्वनाम्नः सुट् इति एतानि कार्याणि न सिद्ध्येयुः। तथा च सर्वशब्दस्य सर्वनामसंज्ञाप्रयुक्तकार्याणाम् अभावः स्यात्। अतः तद्गुणसंविज्ञानम् इत्यपि आश्रियते। बहुव्रीहौ तद्गुणसंविज्ञानम् इति। ते च ते गुणाः तद्गुणाः, तद्गुणानां संविज्ञानं तद्गुणसंविज्ञानम्। अर्थात् तस्य अन्यपदार्थस्य गुणाः विशेषणानि कार्यान्वयतया यत्र विज्ञायन्ते सः तद्गुणसंविज्ञानबहुव्रीहिः इति लभ्यते। लम्बकर्णम् आनय इत्यत्र लम्बौ कर्णौ यस्य सः लम्बकर्णः तं लम्बकर्णम् आनय इत्युक्ते तस्य अन्यपदार्थस्य पुरुषस्य गुणाः विशेषणानि लम्बकर्णवत्वरूपविशेषणं कार्यान्वयितया आनयनरूपक्रियायाम् अन्वयः अस्ति इति हेतोः तद्गुणसंविज्ञानबहुव्रीहेः इदम् उदाहरणं भवति। एवमेव सर्वादीनि सर्वनामानि इत्यत्र सर्वः आदिः येषां तानि इमानि सर्वादीनि इति विग्रहः उच्यते। अत्रापि सर्वशब्दस्य विशेषणत्वम् अन्यपदार्थः विश्व उभ उभय इत्यादि शब्दघटितसमुदायः उद्भूतावयवभेदवान् यः समुदायः सः अन्यपदार्थः तस्य अयं सर्व इति शब्दः अपि अवयवः भवति इति हेतोः अस्यापि सर्वादीनि इति एतानि उद्दिश्य सर्वनामसंज्ञा विधीयते इति कृत्वा सा सर्वनामसंज्ञा सर्व इति शब्दस्यापि सिद्ध्यति। अतः तद्गुणसंविज्ञानस्य इदम् उदाहरणम्। जक्षित्यादयः षट् इत्यत्र जक्ष इति आदयः षट् इत्यत्र इत्यादयः इत्यनेन
जक्ष इत्येतत् रहित षट् धातवः गृह्यन्ते। एवञ्च ते षट् जक्षधातुश्च इति आहत्य सप्तानां तत् अभ्यस्तसंज्ञा सिद्ध्यते। अयमत्र विशेषः अवयवपदार्थैः संयोग समवाय अन्यतरसम्बन्धेन अन्यपदार्थस्य अन्वयः यत्र भवति तत्र तद्गुणसंविज्ञानबहुव्रीहिः इति। पूर्वोक्ते उदाहरणे लम्बकर्णमानय इति उदाहरणे अथवा दीर्घनेत्रम् आनय चित्रगुमानय इत्यादिषु वा लम्बौ कर्णौ यस्य सः दीर्घे नेत्रे यस्य सः चित्राः गावः यस्य सः इति त्रिष्वपि उदाहरणेषु अवयवपदार्थैः संयोग समवाय अन्यतरसम्बन्धेन अन्यपदार्थस्य यत्र अन्वयः तत्र तद्गुणसंविज्ञानबहुव्रीहिः। यथा पूर्वोक्तोदाहरणे लम्बकर्णः दीर्घनेत्रः इति। अत्र लम्बकर्णमानय इत्यत्र दीर्घनेत्रमानय इत्यत्र कर्णस्य अवयवत्वात् अवयवावयविनोः समवायात् एवं तत्र अन्यपदार्थः यः पुरुषः तस्य अवयवपदार्थः लम्बकर्णरूपः अस्य च समवायः सम्बन्धः। एवं दीर्घनेत्रः इत्यत्रापि दीर्घे नेत्रे यस्य सः इत्यै अर्थे नेत्रस्य एवं पुरुषस्य च समवायः सम्बन्धः इति हेतोः अयं तद्गुणसंविज्ञानबहुव्रीहेः उदाहरणरूपः भवति शब्दः। चित्रगुः इति शब्दस्थले चित्राः गावः यस्य सः इति स्वस्वामिभावरूपः सम्बन्धः उक्तः। अत्र गोस्वामिनः चित्राणां गवां च न संयोगः सम्बन्धः न वा समवायः सम्बन्धः। अतः अयम् अतद्गुणसंविज्ञानबहुव्रीहिः। अत एव चित्रगुमानय इत्युक्ते चित्राः गावः न आनीयन्ते, किन्तु चित्रगोस्वामी यः वर्तते स एव आनीयते। यद्यपि संयोग समवाय अन्यतरसम्बन्धेन यत्र अवयवपदार्थैः अन्यपदार्थस्य अन्वयः भवति तत्र तद्गुणसंविज्ञानबहुव्रीहिः इति उक्तं। तथापि क्वचित् तत्सम्बन्धमात्रेणापि तथा तद्गुणसंविज्ञानबहुव्रीहिः इत्येव व्यवह्रियते। यथा नागयज्ञोपवीतिनम् आनय इत्युक्ते नागः यज्ञोपवीतः यस्य सः नागयज्ञोपवीती। बहुव्रीहिसमासे नागः यज्ञोपवीतं यस्य सः नागयज्ञोपवीतः इति उच्यते चेद्वा अत्र नागरूपस्य यज्ञोपवीतस्य तद्वतः पुरुषस्य च बहुव्रीहिसमासः अर्थात् संयोगः सम्बन्धः अस्ति इति हेतोः बहुव्रीहिसमासः अतद्गुणसंविज्ञानबहुव्रीहिः इति न, किन्तु तद्गुणसंविज्ञानबहुव्रीहिः। प्रकृते उक्ता क्रिया नागयज्ञोपवीतिनम् आनय इति। आनयनक्रियायां नागरूपस्य यज्ञोपवीतस्य एवं तद्वतः पुरुषस्य च अन्वयः अस्ति इति हेतोः अयं तद्गुणसंविज्ञानबहुव्रीहेः उदाहरणं भवति अयं शब्दः। किञ्च इदमेव उदाहरणं नागयज्ञोपवीतिनं भोजय इत्युक्ते अत्र नागरूपस्य यज्ञोपवीतस्य भोजनकर्मत्वं नास्ति। नागयज्ञोपवीतवान् यः पुरुषः वर्तते सः भोजनकर्म, अर्थात्
भोजनं नाम निजन्तम् अत्र अभिप्रेतम्। एवञ्च भोजनोद्देश्यतया तद्वान् यः पुरुषः वर्तते स एव अभिप्रेतः, किन्तु तत्र नागरूपस्य यज्ञोपवीतस्य केवलं सम्बन्धः वर्तते, भोजनं यज्ञोपवीतं न करोति। अतः अत्र तथा अन्वयः नास्ति चेदपि संयोग समवाय अन्यतरसम्बन्धेन यत्र क्रियायाम् अन्वयः भवति तत्र तद्गुणसंविज्ञानबहुव्रीहिः। अत्र तथा अन्वयः नास्तीति हेतोः अतद्गुणसंविज्ञानबहुव्रीहिः इति वक्तुं न शक्यते। यतः तत् सम्बन्धमात्रमस्तीति कृत्वा अत्र तद्गुणसंविज्ञानबहुव्रीहिः इति वक्तुं शक्यम्। अत्र च परिभाषायां महाभाष्यकाराणाम् अनुमतिरपि वर्तते, तेषाम् उक्तिरपि अत्र प्रमाणं वर्तते। सर्वादीनीति कोऽयं समासः इति सर्वादीनि सर्वनामानि इति सूत्रे भाष्ये प्रश्नः कृतः। तत्र प्रष्टुः अयम् आशयः, कण्वादिभ्यो गोत्रे सर्वत्र लोहितादिकतन्तेभ्यः इत्यादौ बहुव्रीहि तत्पुरुषयोः एकशेषेण तत्र शकलशब्दस्य अण्प्रत्ययः अण्प्रत्ययान्तरूपम् एवं स्फप्रत्ययान्तरूपञ्च भवति। एवं प्रकृतेपि सर्वादीनि सर्वनामानि इत्यत्र अतद्गुणसंविज्ञानबहुव्रीहिः एवम् अर्थात् सर्वः आदिः येषां तानि सर्वादीनि इति अतद्गुणसंविज्ञानबहुव्रीहिः। एवञ्च सर्व इति शब्दस्य प्रकृते एतावता सर्वनामसंज्ञा न भवति। सर्वश्चासौ आदिश्च सर्वादिः इति कर्मधारयञ्च कृत्वा सर्वादिश्च सर्वादीनि च इति एकशेषे कृते सर्वादीनि सर्वनामानि इत्यत्र सर्वशब्दस्यापि सर्वनामसंज्ञा सिद्ध्यते। अतः केवलबहुव्रीहिर्वा अथवा बहुव्रीहि तत्पुरुषयोः एकशेषे कृते सर्वनामानि इति यद्रूपमागतं तद्वा इति प्रष्टुः आशयः। तदानीं समाधानम् अभिहितं बहुव्रीहिः इति। कोऽस्य विग्रहः इति प्रश्नः कृतः। तस्य विग्रहः कः इति प्रश्नेन पूर्वोक्तः आशयः ज्ञायते। कः इति चेत् बहुव्रीहि कर्मधारययोः एकशेषः कृतो वा। बहुव्रीहिर्नाम अतद्गुणसंविज्ञानबहुव्रीहिः, अर्थात् तेन बहुव्रीहिणा सर्वशब्दस्य सर्वनामसंज्ञा न सिद्ध्यति इति। एवञ्च तत्र प्रष्टुः आशयं वयम् अनेन श्लोकेन जानीमः। कण्वात्तु शकलः पूर्वः कतादुत्तर पूर्वोत्तरं तदन्तादि स्फाणौ तत्र प्रयोजनम् इति। एवञ्च तत्र यथा एकशेषेण निर्वाहः तद्वत् प्रकृतेपि एकशेषेण निर्वाहः भवितुमर्हति वा इति। एवं बहुव्रीहौ तद्गुणसंविज्ञानमपि इति भाष्यकारैः सर्वादीनि सर्वनामानि इति सूत्रे उक्तम्। तद्यथा चित्रवाससमानया लोहितोष्णीषाः ऋत्विजः प्रचरन्ति तद्गुण एव आनीयते तद्गुणाश्च प्रचरन्ति इति सर्वादीनि सर्वनामानि इति सूत्रे भाष्ये भाष्यकारैः तद्गुणसंविज्ञानबहुव्रीहिः आश्रीयते तद्गुणाश्च प्रचरन्ति ऋत्विजः इति तस्य प्रामाण्यं प्रदर्शितम्। ततश्च तृतीया परिभाषा वर्तते चानुकृष्टं नोत्तरत्र इति। चेन
अनुकृष्टम् उत्तरत्र नानुवर्तते इति। तर्हि प्रकृते एवं पश्यामः, चेन अनुवृत्तस्य अन्यत्र अनुवृत्तौ कः दोषः इति। वदस्सुपि क्यप्च इति सूत्रं। तत्र च इत्यनेन अचो यत् इत्यतः यत् इति प्रत्ययः अनुवर्तते। तथा च ब्रह्म इति उपपदपूर्वक वदधातोः वदस्सुपि क्यप्च इति सूत्रेण क्यप् भवति इति पक्षे वद क्या इति जाते अनुबन्धलोपे ब्रह्म वद या इति जाते वचिस्वपि यजादीनां किति इत्यनेन संप्रसारणे कृते संप्रसारणाच्च इति सूत्रेण पूर्वरूपे ब्रह्म उद् या इति जाते आद्गुणः इति सूत्रेण गुणे ब्रह्मोद्या इति जाते विशिष्टस्य प्रातिपदिकत्वात् सुप्रत्यये ब्रह्मोद्यम् इति रूपम्। एवं तस्मादेव वदधातोः चात् यत् प्रत्ययः तथा च ब्रह्म वद या ब्रह्मवद्या इति जाते सुप्रत्यये कृते ब्रह्मवद्यम् इति। एतदनन्तरसूत्रं वर्तते भुवो भावे इति। अत्र क्यबेव अनुवर्तते, अतः ब्रह्मभूयम् इति एकमेव रूपं तत्र इष्यते। अर्थात् ब्रह्मोपपदकात् भूधातोः भुवो भावे इति सूत्रेण क्यप्रत्यये ब्रह्म भू क्या इति जाते अनुबन्धलोपे ब्रह्म भूया इति जाते तस्मात् सुप्रत्यये ब्रह्मभूयम् इत्येव। यत् इति प्रत्ययः अर्थात् वदस्सुपि क्यप्च इति सूत्रे चात् अनुवृत्त यत् प्रत्ययः अत्र नानुवर्तते। अतः ब्रह्मभव्या इति रूपं न भवति। चेन यत् प्रत्ययस्य यदि अनुवृत्तिः स्यात् तर्हि चकारेण यदि अनुवृत्तिः स्यात्, चानुकृष्टस्य उत्तरत्र अनुवृत्तिः यदि स्यात् तर्हि भुवो भावे इत्यत्रापि यत्प्रत्ययः भवति चेत् ब्रह्मभव्यम् इत्यपि रूपं स्यात्। तर्हि यद्यनुवृत्तिः स्वीक्रियते तर्हि ब्रह्मभव्यम् इति रूपं प्राप्नोति। ब्रह्मा इत्युपपदपूर्वक भूधातोः यत्प्रत्यये ब्रह्मा भू या इति जाते अत्र यत्प्रत्ययनिमित्तीकृत्य गुणः स्यात्। यदि गुणः भवति तर्हि वान्तो यि प्रत्यये इत्यनुवर्तमाने धातोस्तन्निमित्तस्यैव इत्यनेन अवादेशे सति ब्रह्मभव्या इत्यपि रूपं प्राप्नोति। अतः ब्रह्मभव्या इति रूपस्य वारणाय इयं परिभाषा आश्रियते चानुकृष्टं नोत्तरत्र इति। चानुकृष्टं नोत्तरत्र इति। चेन अनुकृष्टं चानुकृष्टं तत् उत्तरत्र न संबध्यते। चकारेण यस्य पदस्य अनुवृत्तिर्वर्तते तद् उत्तरत्र न संबध्नाति इति अर्थः। एवञ्च वदस्सुपि क्यप्च इत्यत्र च इति प्रत्ययेन यतः अनुवर्तनात् तत् अग्रिमसूत्रे भुवो भावे इति सूत्रे नानुवर्तते। नानुवर्तते इति हेतोः ब्रह्मभव्या इति रूपं न भवति। भूधातोः यत् प्रत्ययः चेन अनुकृष्टः न भवति इति कृत्वा इदं रूपं न भवति इति प्रयोजनं साध्यते। अस्याः परिभाषायाः ज्ञापकं किम् इति चेत् स्वादुमि णमुल् इत्यतः णमुल् इत्यस्य अनुवृत्त्या एव सिद्धे
अव्यये अयथाभिप्रेताख्याने कृयः क्त्वाणमुलौ इति सूत्रे नमुल्ग्रहणं ज्ञापकम्। तत् कथम् इति चेत् अव्यये अयथाभिप्रेताख्याने कृयः क्त्वा च इत्येव सूत्रं भवतु। चकारात् स्वादमिणमुल् इति सूत्रात् नमुल् इति अनुवर्तते। तथा च अव्यये अयथाभिप्रेताख्याने कृयः क्त्वा इति प्रत्ययः भवति। एवं कृञ् धातोः चात् नमुल् अपि सिद्ध्यति। एवं च कृञ् धातोः अव्यये उपपदे अयथाभिप्रेताख्यानरूपे अर्थे गम्यमाने क्त्वा प्रत्ययः नमुल् प्रत्ययश्च सिद्ध्यति इति कृत्वा तस्मिन् सूत्रे क्रियमाणं नमुल् ग्रहणं व्यर्थम्। व्यर्थीभूय परिभाषां ज्ञापयति। तत् कथम् इति चेत् उत्तरसूत्रे तिर्यच्यपवर्गे इत्यत्र उभयोः अनुवृत्तिः अपेक्ष्यते। तिर्यच्यपवर्गे इति सूत्रे तिर्यक् कृत्वा तिर्यक् कृत्य तिर्यक्कारम् इति त्रीणि उदाहरणानि भवन्ति। तत्र नमुल् यद्यनुवर्तते तर्हि पृथग्ग्रहणस्य चारितार्थ्यं वक्तुं न शक्यते। तथा हि तिर्यच्यपवर्गे इत्यत्र क्त्वा नमुलोः उभयोरपि अनुवृत्तिः सिद्धान्तरीत्या अपेक्ष्यते। उक्तेषु उदाहरणेषु क्त्वान्तम् एवं नमुलन्तञ्च उदाहृतं वर्तते। तर्हि तिर्यच्यपवर्गे इत्यत्र उभयोः अनुवृत्तिः चेन यदि सिद्ध्यति तर्हि तस्मिन् सूत्रे अर्थात् अव्यये अयथाभिप्रेताख्याने कृञः क्त्वाणमुलौ इत्यत्र क्रियमाणं नमुल्ग्रहणं सूत्रकारस्य अयमाशयः। नमुलः अनुवर्तनेनैव सिद्धे पुनः नमुल्ग्रहणं कर्तुः सूत्रकारस्य अयमाशयः। यदि च इति पाठ्यते तर्हि चेन अनुकृष्टम् उत्तरत्र तिर्यच्यपवर्गे इत्यत्र नानुवर्तेत। अतः उभयोः सिद्ध्यर्थं तत्र नमुल्ग्रहणं कृतं। नमुल् नानुवर्तेत यतोहि पूर्वत्र अनुवर्तनात्। अतः पृथग्ग्रहणस्य चारितार्थ्यम् अभिप्रेतं सूत्रकारेण। इयं परिभाषा अनित्या। तृतीया च होश्छन्दसि इति सूत्रेण जुहोतेः कर्मणि तृतीया भवति चात् द्वितीया इति तस्य सूत्रस्य अर्थः। तृतीया च इत्यत्र चात् पूर्वसूत्रात् द्वितीया अन्तरान्तरेण युक्ते इत्यत्र अनुवृत्तिः दृश्यते। अर्थात् अन्तरान्तरेण युक्ते इति सूत्रेण तृतीया द्वितीया च उच्यते। तत्र चेन अनुवृत्तायाः द्वितीयायाः अनुवृत्तिः स्वीकृता। यदि चानुकृष्टं नोत्तरत्र इति परिभाषा नित्या स्यात् तर्हि तृतीया च होश्छन्दसि इत्यत्र चेन अनुवृत्तायाः द्वितीयायाः अन्तरान्तरेण युक्ते इत्यत्र अनुवृत्तिः न स्यात्। तथापि तत्र तस्याः अनुवृत्तिं स्वीकृत्यैव इदं प्रयोजनम् अर्थात् विभक्तिद्वयसिद्धिरूपप्रयोजनम् उच्यते। अतः इयं परिभाषा अनित्या इति ज्ञायते। यद्येषा नित्या नानुवर्तेत द्वितीया इति, किन्तु अनुवर्तिता। अतः ज्ञायते इयम्
अनित्या इति। किञ्च इयं भाष्यविरुद्धा इति च ज्ञायते। कथमिति चेत् लुटिचक्लुपः इति सूत्रे सर्वचकारप्रत्याख्यानभाष्यं वर्तते। सर्वेऽपि चकाराः अष्टाध्याय्यां यत्र यत्र यावन्तः वर्तन्ते तेषां सर्वेषामपि प्रयोजनं नास्ति इति। कथम् इति चेत् अनुवृत्त्यर्थं चकारः न क्रियताम्। तर्हि यदि चकारः न भवति तर्हि कथम् अनुवृत्तिः निवृत्तिर्वा इति प्रश्नः जागर्ति। तदानीं समाधानमुक्तं स्वरितत्वप्रतिज्ञा बलात्। अर्थात् स्वरितेनाधिकारः इति सूत्रं भगवता पाणिनिना प्रणीतं। तत्र अनुवृत्तिर्वा निवृत्तिर्वा स्वरितत्वप्रत्यभिज्ञया ज्ञातव्यम्। तर्हि यस्मिन् पदे स्वरितत्वं वर्तते तत्पदम् उत्तरत्र अनुवर्तते। एवञ्च चकारः नास्ति चेदपि तत्र तत्र स्वरितत्वप्रतिज्ञा बलात् अनुवृत्तिः ज्ञायते। अपि च स्वरितत्वम् अस्ति चेदपि इदं स्वरितत्वयुक्तं शब्दस्वरूपं कियत्पर्यन्तम् अनुवर्तते इत्यत्र तु व्याख्यानातिरिक्ता गतिः कापि नास्ति। अतः व्याख्यानाद्वा एवं संभवति अनुवृत्तिः एवं निवृत्तिश्च कियत्पर्यन्तमिति। अतः सर्वचकारप्रत्याख्यानपर भाष्यप्रामाण्येन इयं नास्ति इति ज्ञायते। किञ्च कुलिजाल्लुक्खौ च इति सूत्रभाष्यविरुद्धा च इयम्। आढकाचितपात्रात् खोन्यतरस्यां द्विगोष्ठंश्च कुलिजाल्लुक्खौ च इति त्रीणि सूत्राणि वर्तन्ते। तत्र आढकाचितपात्रात् खोन्यतरस्याम् इति सूत्रात् खः इति अनुवर्तते द्विगोष्ठंश्च इति सूत्रे। अत्र चेन अनुवृत्तः खः यः वर्तते सः कुलिजाल्लुक्खौ च इत्यनेनैव अनुवर्तते इति कृत्वा कुलिजाल्लुक्खौ च इति सूत्रे खग्रहणं प्रत्याख्यातं भाष्ये। तर्हि एतावता किं सिद्धं? च इत्यनेन अनुवृत्तस्य खस्य उत्तरसूत्रे अनुवृत्तिं कृत्वा तत्र अर्थात् कुलिजाल्लुक्खौ च इति सूत्रे अनुवृत्तिं कृत्वा तत्र खग्रहणस्य प्रत्याख्यानं कृतम्। यद्यपि सकलचकारप्रत्याख्यानम् इति पक्षः आश्रियते चेत् इदं प्रयोजनं न सिद्ध्यति, किन्तु स्थितस्य गतिश्चिन्तनीया इत्यनुरोधेन तत्रत्यभाष्यानुरोधेन च यदि इयं परिभाषा स्यात् तर्हि चकारेण अनुवृत्तिः न स्यात्। अनुवृत्तिः यदि न स्यात् कुलिजाल्लुक्खौ च इत्यत्र चकारेण अनुवृत्तिः यदि न स्यात् तर्हि तत् प्रत्याख्यानं च न संगच्छते। अतः इयं भाष्यविरुद्धा इत्यपि ज्ञायते।